नमो भगवते वासुदेवाय। अथ षोडशोऽध्यायः। श्रीशुक उवाच। विलोक्य दूषितां कृष्णां कृष्णः कृष्णाहिना विभुः तस्या विशुद्धिमन्विच्छन् सर्पं तमुद्वासयत्। राजोवाच। कथमन्तर्जले गाधे न्यगृह्णाद् भगवानहिं स वै बहो युगावासं यथासीत् विप्रकथ्यतां। ब्रह्मन् भगवतस्तस्य भूम्नः स्वच्छन्दवर्तिनः गोपालोदारचरितं कस्तप्येतामृतं जुषन्। श्रीशुकुवाच। कालिन्द्यां कालीयस्यासीत् हृदः कश्चित् विषाग्निना शप्यमाणोपयायस्मिन् पतन्त्युपरिगाः खगाः। विप्रुस्मता विशोदोर्मि मारुतीनाभिमर्शिताः म्रियन्ते तीरिगायस्य प्राणिनः स्थिरजङ्गमाः। तं चण्डवेगविसुवीर्यमवेक्ष्य तेन दुष्टां नदीं च खलसंयमनावितारः कृष्णः कदम्बमधिरुह्य ततोऽतितुङ्ग मा स्फोट्य गाढिरसनोऽन्यपतद्विशोदे। सर्पहृदः पुरुषसारिनिपातवेग सञ्क्षोभितोरगविशोच्छ्वसिताम्बुराशिः पर्यप्लुतो विषकषाय विभीषणोर्मिर्धावन् शतमनन्ति बलस्य किं तत्। तस्य हृदये विहरतो भुजदण्डगूढ बार्गो समङ्गवरवारण विक्रमस्य आश्रित्य तस्वसदनाभिभवं निरीक्ष्य चक्षुस्रवाः समसरत्तदमृश्यमाणः। तं प्रेक्षणीय सुकुमारघनावदातं श्रीवत्सपीतवसनं स्मितसुन्दरास्यं क्रीडन्तमप्रतिभयं कमलोदराङ्घ्रिं सन्दस्य मर्मसुरसा भुजया चछाद। तं नागभोगपरिवीतमदृष्टचेष्ट मालोक्य तत्प्रियसखाः पशुपाभ्रसार्ताः कृष्णेऽर्पितात्मसुहृदर्थकलत्रिकामा दुःखानुशोकभयमूढधियो निपेतुः। गावो वृषा वत्सतर्यः क्रन्दमाना सुदुःखिताः कृष्णे न्यस्तीक्ष्णा भीता रुदत्य इव तस्थिरे। अथ व्रजे महोत्पातास्त्रिविधा ह्यति दारुणाः उत्पेतुर्भुवि दिव्यात्मन् यासन्नभयशंसिनः। तानालक्ष्य भयोद्विग्ना गोपानन्दपुरोगमाः विना रामेण गाः कृष्णं ज्ञात्वा चारयितुं गतम्। तैर्दुर्निमित्तैर्निधनं मत्वा प्राप्तिमतद्विदः तत्प्राणास्तन्मनस्कास्ते दुःखशोके भयातुराः। आबालवृद्धवनिताः सर्वेङ्गपशुवृत्तयः निर्जग्मुर्गोकुलादीनाः कृष्णदर्शनलालसाः। तांस्तथा कातरान् वीक्ष्य भगवान् माधवो बलः प्रहस्य किञ्चिन्नोवाच प्रभावज्ञोऽनुजस्य सः। तेन वेशमाडादयितं कृष्णं सूचितया पदैः भगवल्लक्षणैर्जग्मुः पदव्या यमुनातटम्। ते तत्र तत्राब्जैवाङ्कुशासने ध्वजोपपन्नानि पदानि विष्पतेः मार्गे गवामन्यपदान्तरान्तरे निरीक्ष्य माडाययुरङ्गसत्वराः। अन्तर्हृदे भुजगभोगपरीतमारात् कृष्णं निरीहमुपलभ्य जलाशयान्ते गोपाश्च मूढधृष्णान् परितः पशूंश्च सङ्क्रन्दतः परमकस्मलमापुरार्ताः। गोप्योऽनुरक्तमनसो भगवत्यनन्ते तत्सौहृदस्मितविलोकगिरः स्मरन्त्यः। ग्रस्ते हिना प्रियतमे भ्रसुदुःखतप्ताः शून्यं प्रियव्यतिहृतं ददृशुस्त्रिलोकम्। ताः कृष्णमातरमपत्यमनुप्रविष्टां तुल्यव्यथाः समनुगृह्य शुचः श्रवन्त्यः। तास्ताव्रजप्रियकथाः कथयन्त्यासन् कृष्णाननेऽर्पितदर्शो मृतकप्रतीकाः। कृष्णप्राणान् निर्विशतो नन्दादीन् वीक्षितं हृदं प्रत्यसेदत् स भगवान् रामः कृष्णानुभाववित्। इत्थं स्वगोकुलमनन्यगतिं निरीक्ष्य सस्त्रीकुमारमतिदुःखितमात्महेतोः आज्ञायमर्त्यपदवीमनुवर्तमानः स्थित्वा मुहूर्तमुदतिष्ठ दुरङ्गबन्धात्।
तत्प्रथ्यमानवपुषा व्यथितात्मभोगस्त्यक्तोन्नमय्य कुपिता स्वफलान् भुजङ्गः तस्थौ सुसंच्छ्वसनरन्ध्रविशाम्बरीसस्तब्देक्षणोन्मुखमुखो हरिमीक्षमाणः तं जिह्वया दुशिखया परिलेलिहानं द्वे स्रक्किणी ह्यति करालविशाग्निदृष्टिं क्रीडन्नमुं परिससार यथा खगेन्द्रो बभ्रामसोऽप्यवसरं प्रसमीक्षमाणः एवं परिभ्रमः तौज समुन्नतांस मानम्य तत्प्रथुशिरः स्वधिरूढ आद्यः तन्मूर्धरत्ननिकरस्परसातिताम्र पादाम्बुजोऽखिलकलादिगुरुर्ननर्त तं नर्तुमुद्यतमवीक्ष्य तदा तदीय गन्धर्वसिद्धसुरचारणदेवबद्ध्वः प्रीत्या मृदङ्गपडवानकवाद्यगीत पुष्पोपहारनुतभिः सहसोपसेदुः यद्यच्छिरोन्नमितिङ्गसतैकशीर्षस्तत्तन्ममर्दखरदण्डधरोऽङ्घ्रिपातैः क्षीणायुषो भ्रमत उल्बणमास्यतोऽस्रं नस्तो वमनपरमकस्मलमापनागः तस्याच्छविरकरलमधुवमतः शिरस्सु यद्यत्समुन्नमति निःश्वसतोरसोच्चैः नत्यन्पदानुनमयन् तमयां बभूव पुष्पैः प्रपूजित इवेह पुमान् पुराणः तच्चित्रताण्डव विरुग्णफणातपत्रो रक्तं मुखैरुरुवमन्रपभग्नगात्रः स्मृत्वा चराचर गुरुं पुरुषं पुराणं नारायणं तमरणं मनसा जगाम कृष्णस्य गर्भजगतोऽतिभरावसन्नं पांश्लिप्रहा परिरुग्णफणातपत्रं दृष्ट्वा हिमाद्यमुपसेदुरमुस्य पत्न्या आर्ताः श्लथद्वसनभूषणकेशबन्धाः तास्तं सुविघ्नमनसोत पुरस्कृतार्भाः कायं निधाय भुवि भूतपतिं प्रणेमुः साध्व्यः कृताञ्जलिपुटाः शमलस्य भर्तुर्मोक्षेप्सवः शरणदं शरणं प्रपन्नाः न्यायो हि दण्डः कृतकिल्बिषेऽस्मिंस्तवावतारः खलनिगृहाय रिपोः सुतानामपि तुल्यदृष्टे धत्सेदमं फलमेवानुशंसन् अनुग्रहोऽयं भवतः कृतो हि नो दण्डो सतां ते खलु कल्मषापः यद्दण्डसूकत्वममुस्य ते हिनः क्रोधोऽपि तेऽनुग्रह एव सम्मतः तपः सुतप्तं किमनेन पूर्वं निरस्तमानेन च मानदेन धर्मोऽथवा सर्वजनानुकम्पया यतो भवांस्तुष्यति सर्वजीवः कस्यानुभावोऽस्य न देव विद्महे तवाङ्घ्रिरेणुस्पर्शाधिकारः यद्वाञ्छया श्रीललनाचरत्तपो विहाय कामान् सुचिरं धृतव्रता ननाकपृष्ठं न च सार्वभौमं न पारमेष्ठ्यं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा वाञ्छन्ति यत्पादिरजः प्रपन्नाः तदेश नाथापि दुरापमन्यैस्तमोजनिः क्रोधवशोऽप्यहि सः संसारचक्रे भ्रमतः शरीरिणो यदिच्छतः स्याद्विभवः समक्षः नमस्तुभ्यं भगवते पुरुषाय महात्मने भूतावासाय भूताय पराय परात्मने ज्ञानविज्ञाननिधये ब्रह्मणेऽनन्तशक्तये अगुणाय विकाराय नमस्ते प्राकृताय च कालाय कालनाभाय कालावयवसाक्षिणे विश्वाय तदुपद्रष्टे तत्कर्त्रे विश्वहेतवे भूतमात्रेन्द्रियप्राण मनोबुद्ध्याशयात्मने त्रिगुणेनाभिमानेन गूढस्वात्मानुभूतये नमोऽनन्ताय सूक्ष्माय कूटस्थाय विपश्चिते नानावादानुरोधाय वाच्यवाचकशक्तये नमः प्रमाणमूलाय कवये शास्त्रयोनये प्रवृत्ताय निवृत्ताय निगमाय नमो नमः नमः कृष्णाय रामाय वसुदेवसुताय च प्रद्युम्नाय निरुद्धाय सात्वतां पतये नमः नमो गुणप्रदीपाय गुणात्मच्छादिनाय च गुणप्रत्युपलक्ष्याय गुणद्रष्टे स्वसंविदे अव्याकृतविहाराय सर्वव्याकृतसिद्धये ऋषिकेश नमस्तेस्तु मुनये मौनशीलिने परावर गतिज्ञाय सर्वाध्यक्षाय ते नमः अविश्वाय च विश्वाय तद्द्रष्टेस्य च हेतवे
त्वं ह्यस्य जन्मस्थिति संयमान् प्रभो गुणैरनीहो कृतकालशक्तिधृक् तत्तस्वभावान् प्रतिबोधयन् सतः समीक्षया मोघविहारे ईहसे तस्यैव ते मोस्तनवस्त्रिलोक्यां शान्ता अशान्ता उत मूढयोनयः शान्ताः प्रियास्ते यधुनावितुं सतां स्थातुश्च ते धर्मपरीप्सये हतः अपराधः सकृद्भर्त्रा सोढव्यः स्वप्रजाकृतः छन्तु मर्हसि शान्तात्मन् मूढस्या त्वामजानतः अनुगृह्णी स्व भगवन् प्राणास्त्यजति पन्नगः स्त्रीणां न साधु शौच्यानां पतिः प्राणः प्रदीयताम् विधेहि ते किङ्करीणा मनुष्ठेयं तवाज्ञया यच्छ्रद्धयानुतिष्ठन् वै मुच्यते सर्वतो भयात्। श्रीशुक उवाच इत्थं नागपत्नीभिः भगवान् समभिष्टुतः मूर्छितं भग्नशिरसं विससर्जाङ्घ्रिकुट्टनैः प्रतिलब्धेन्द्रियप्राणः कालियः शनकैर्हरिं कृच्छ्रात् समुच्छ्वसन्दीनः कृष्णं प्राहि कृताञ्जलिः। काली उवाच वयं खलाः सहोत्पत्त्या तामसा दीर्घमन्यवः स्वभावो दुस्त्यजो नाथ लोकानां यतसद्ग्रहः त्वया सृष्टमिदं विश्वं धातर्गुणो विसर्जनं नानास्वभाववीर्यौजो योनि बीजाशयाकृति वयं च तत्र भगवन् सर्पा जात्युर्मन्यवः कथं त्यजामस्त्वन्मायां दुस्त्यजां मोहिताः स्वयं भवान् हि कारणं तत्र सर्वज्ञो जगदीश्वरः अनुग्रहं निग्रहं वा मन्यसे तद्विधेहिनः। श्रीशुक उवाच इत्याकर्ण्यवचः प्राह भगवान् कार्यमानुषः नात्र स्थेयं त्वया सर्प समुद्रं याहिमाचिरं स्वज्ञात्यपत्यदाराढ्यो गोनृभिर्भुज्यतां नदी या एतत् संस्मरेन्मर्त्यस्तुभ्यं मदनुशासनं कीर्तयन्नुभयोः सन्ध्योर्न युष्मद्भयमाप्नुयात् योऽस्मिन् स्नात्वा मदा क्रीडे देवादिस्तर्पयेज्जलैः उपोष्यमान् स्मरन्नर्चे सर्वपापैः प्रमुच्यते द्वीपं रमणकं हित्वा हृदमेतमुपाश्रितः यद्भयात् स सुपर्णस्त्वां नाद्यान्मत्पादलाञ्छितम्। श्रीशुक उवाच एव मुक्तो भगवता कृष्णेनाद्भुतकर्मणा तं पूजयामास मुदा नागपत्न्यश्च सादरं दिव्याम्बरशृङ्गमणिभिः परार्घ्यैरपि भूषणैः दिव्यगन्धानुलेपैश्च महत्योत्पलमालया पूजयित्वा जगन्नाथं प्रसाद्य गरुडध्वजम् ततः प्रीतोऽभ्यनुज्ञातः परिक्रम्याभिवन्द्यतं सकलत्र सुहत्पुत्रो द्वीपमब्धि जगामः तदैव सामृतजला यमुना निर्विषाभवत् अनुग्रहात् भगवतः क्रीडामानुषरूपिणः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कालीयमोक्षणं नाम 16ोऽध्यायः। श्रीकृष्णार्पणमस्तु।